गणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामधिप्रियवतु वाग्देव्यै नमः। श्रीगुरो नमः। हरिः ओम्। शङ्करारूपेण लक्षितं वन्ये युगलभूत्यया किङ्करीयस्य कामाय शङ्कराचार्यमाश्रये। प्रह्लादेवो यो नृसिंहः परो हरिः नृसिंहोपासकं नित्यं मधुरं भजे। श्रीसच्चिदानन्दशिवाभिरारभ्य विदानियतेन्द्रान् विद्यानिधेन मन्त्रनिधेन सदात्मनिष्ठान् भजे स्वरूपान्। मध्याह्ननिरतं विषजेभ्यः पराङ्मुखम् नौरिशास्त्रे च निष्णातं चन्द्रशेखरभारतीम् विवेकिनं महाप्रज्ञं धैर्यौदार्यक्षमानिधिं सदाभिनवपूर्वं तं विद्यां भजे। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारतीम्। न कर्मणा न प्रजया फलेन त्यागेनैके अमृतत्वमानशुः फलेन नाकन्नहितं गुहायां बुद्ध्याजनेतद्युतयो विशन्ति। वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयश्वत्थतत्त्वाः ते ब्रह्मलोके च परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। दक्रं विपापं परमेश्वभूतं यत्पुण्डरीकं पुनरभ्युपगच्छन् तत्रापि दक्रं गगनं दिशो तत्तुस्त्रिनियतं तत्तदुपादितव्यम्। यो वेदादोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परः स महेश्वरः। श्रीमत्परमहंसपरिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारावारपारेण यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाधिष्ठाङ्ग योगानुष्ठाननिष्ठा ततश्चक्रवर्ती अनाद्यविच्छन्द श्रीशङ्कराचार्यगुरुपरम्परा प्राप्ता चत्तर्षणस्थापनाचार्या व्याख्यानसिंहासनाधीश्वरा सकलनिगमागमसारहृदया साङ्ख्यप्रयप्रतिपादका वैदिकमार्गप्रवर्तका सर्वतन्त्रस्वतन्त्रा आदिराजधानी विद्यानगरमहाराजधानी कर्णाटकसिंहासनप्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपरमराधीश्वर तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधका श्रीमज्जगद्गुरु श्रीमदभिनवविद्यादेवस्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्री श्री भारती तीर्थमहास्वामिनां तत्करकमलसञ्जाता श्रीमज्जगद्गुरु श्री श्री विदुषेखरभारती महास्वामिनां च चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। चरणं पवित्रं विदतं पुराणय्येन भूतस्तरति निष्कृतं तेन पवित्रेण शुद्धेन भूता अपि पाप्मानमरादिन्तरेम। सद्गुरुचरणारविन्दाभ्यां नमः। मनोरथान् प्रार्थयामि नमस्करोमि। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। इष्टदेवता कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। मनोरथान् प्रार्थयामि नमस्करोमि। అందరూ చెప్పండి. ఇదం ఫలం మయా దేవ స్థాపితం పురతః తవ తేన మే సఫల అవాప్తిః భవేత్
జన్మని ఇహ జన్మని. గోటవాద్యం వాద్యం గోట. ప్రార్థన చేసుకొని గురువు ప్రార్థన చేసుకొని ఎవరు గ్రామదేవత ఎవరు? మహాకాళీ మహాలక్ష్మీ మహాసరస్వతే గురువినే శ్రీ జగజ్జననీ శ్రీ విరూపాక్షమ్మదేవ్యై నమః. శరణాగతేనామృతాపరాజనే గురవస్యార్చనే దేవి నారాయణమోతుతే మనోరత్నాన్ని ప్రార్థయామి నమస్కరోమి. పట్టుకుని పెట్టేయండి. ప్రార్థన చేసుకుని అమ్మవారి ప్రార్థన చేసుకొని చేసేటువంటి కార్యక్రమము నిర్విఘ్నంగా కానీ మంచిది కానీ ప్రార్థన చేసుకొని కూర్చోండి. అందరూ కూర్చోండి. Ini